अथ शान्तिकरणम्। ॐ शन्न इन्द्राग्नि भवतामहोभिः शन्न इन्द्रावरुणा रातहव्या शमिन्द्रा सोमा सुविताय शंयो शन्न इन्द्रा पूषणा वाजसातौ। ॐ शन्नो भग शमुना सन्सोऽस्तु शन्ना पुरन्धि शमुसन्तु रायः शन्न सत्यस्य सुयमस्य शंस शन्नो अर्यमा पुरुजातु अस्तु। ॐ शन्नो धाता शमुधर्ता नो अस्तु शन्न उरुचि भवतु स्वदाभिः शं रोदसी बृहति शन्नो अद्रि शन्नो देवानां सुहवानि सन्तु। ॐ शन्नो अग्निर्ज्योतिरनीको अस्तु शन्नो मित्रावरुणावश्विनाशम् शन्न सुकृतां सुकृतानि सन्तु शन्न इशिरो अभिवातु वातः। ॐ शन्नो द्यावा पृथिवी पूर्वहूतौ शमन्तरिक्षं दृशयेनो अस्तु शन्न ओषधिर्वनिनो भवन्तु शन्नो रजसस्पतिरस्तु जिष्णु। ॐ शन्न इन्द्रो वसुभिर्देवो अस्तु शमादित्येभिर्वरुणः सुशंसः शन्नो रुद्रो रुद्रेभिर्जलाशः शं नस्त्वष्टाग्नाभिः शृणोतु। ॐ शन्न सोमो भवतु ब्रह्म शन्न शन्नो ग्रावाणः शमुसन्तु यज्ञाः शन्न स्वरूणां मितयो भवन्तु शन्न प्रश्वसंवस्तु वेदिः। ॐ शन्न सूर्य उरुचक्षा उदेतु शं नश्चतस्र प्रदिशो भवन्तु शन्न पर्वता ध्रुवयो भवन्तु शन्न सिन्धव शमुसन्त्वापः। ॐ शन्नो अदितिर्भवतु व्रतेभिः शन्नो भवन्तु मरुतस्वर्गा शन्नो विष्णु शमुपूषानो अस्तु शन्नो भवित्रं शंवस्तु वायुः। ॐ शन्नो देव सविता त्रायमाण शन्नो भवन्तु शशो विभाति शन्न पर्जन्यो भवतु प्रजाभ्यः शन्न क्षेत्रस्य पतिरस्तु शम्भु। ॐ शन्नो देवा विश्वदेवा भवन्तु शं सरस्वती सधीभिरस्तु शमभिषा च शमुरातिशा च शन्नो दिव्या पार्थिवा शन्नो अप्या। ॐ शन्न सत्यस्य पदयो भवन्तु शन्नो अर्वन्तः शमुसन्तु गावः शन्न रिभव सुकृता सुहस्ता शन्नो भवन्तु पितरो हवेषु। ॐ शन्नो अज एकपाद्देवो अस्तु शन्नो ईर्बुध्न्यः शं समुद्रः शन्नो अपां नपात्पेरुरस्तु शन्न पृश्निर्भवतु देवगोपा। ॐ इन्द्रो विश्वस्य राजते शन्नो अस्तु द्विपदे शञ्चतुष्पदे। ॐ शन्नो वातः पवतां शं नस्तपतु सूर्यः शन्नः कनिक्रदद्देवः पर्जन्यो अभिवर्षतु। ॐ आहानिशं भवन्तु नः शं रात्रिः प्रतिधीयताम् शन्न इन्द्राग्नि भवतामवोभिः शन्न इन्द्रावरुणा रातहव्या शन्न इन्द्रा पूषणा वाजसातौ शमिन्द्रा सोमा सुविताय शंयोः। ॐ शन्नो देवीरभिष्टय आपो भवन्तु पीतये शंयोरभिस्रवन्तु नः। ॐ द्यौः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि। ॐ तच्चक्षुर्देव हितं पुरस्ताच्छुक्रमुच्चरत् पश्येम शरदः शतं जीवेम शरदः शतं शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमदीनास्याम शरदः शतं भूयश्च शरदः शतात्। ॐ यज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तथैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। ॐ येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विदधेषु धीराः यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। ॐ यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु। यस्मान्न ऋते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। ॐ येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। ॐ यस्मिन् ऋचः सामयजूंषि यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिश्चित्तं सर्वमूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। ॐ सुषारथिरश्वानि वयन्मनुष्यान्नेनीयते भीषुभिर्वाजिन इव हृत्प्रतिष्ठं यदजिरं यविष्टं तन्मे मनः शिवसङ्कल्पमस्तु। ॐ सनः पवस्वशं गवे शं जनाय शमर्वते शं राजन्नोषधीभ्यः। ॐ अभयं नः करत्यन्तरिक्षमभयं द्यावा पृथिवी उभे इमे अभयं पश्चादभयं पुरस्तादुत्तरादधरादभयं नो अस्तु। ॐ अभयं मित्रादभयममित्रादभयं ज्ञातादभयं परोक्षात् अभयं नक्तमभयं दिवानः सर्वा आशा मम मित्रं भवन्तु। इति शान्तिकरणम्।